गणनायकाष्टकम् प्रार्थना शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजानन पद्मार्कं गजानन महर्निशं अनेकदंतं भक्तानां एकदंतमुपास्मये एकदंतं महाकायं तप्त कांचन सन्निभं लंबोदरं विशालाक्षं वंदेहं गणनायकं मौंजी कृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दु सकलं मौलौ वंदेहं गणनायकं चित्ररत्न विचित्रांगं चित्रमाला विभूषितं कामरूपधरं देवं वंदेहं गणनायकं गजवक्तं सुरश्रेष्ठं कर्णचामरभूषितं पाशांकुशधरं देवं वंदेहं गणनायकं मूषिकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीरं वंदेहं गणनायकं यक्षकिन्नरगंधर्व सिद्धविद्याधरै सदा स्तूयमानं महाबाहुं वंदेहं गणनायकं अंबिका हृदयानंदं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मत्तं वंदेहं गणनायकं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वंदेहं गणनायकं ఇది ప్రతి నిత్యము అష్టకము పఠించినచో విద్య వినయ విజయ వైభవాలకి సర్వకార్య సిద్ధికి పఠించవలసిన అష్టకమిది. నమస్తే అండి.